आज आप दिव्य महागणपति वज्र पंजर कवच श्रवण करने जा रहे हैं, जिसके हमने पूर्ण 5 पाठ आपको श्रवण कराने के लिए उपलब्ध कराए हैं। गणेश भगवान का यह कवच आपकी सुरक्षा करता है, हर प्रकार की बुरी बाधा से नकारात्मक शक्तियों का नाश करता है, दारिद्रता दूर हो जाती है, रोग व्याधि ग्रह बाधा कष्ट संकट विघ्न विपत्ति टल जाते हैं, शत्रुओं के ऊपर विजय की प्राप्ति होती है। चलिए श्रवण करते हैं भगवान गणेश का ध्यान करते हुए महागणपति वज्र पंजर कवच और भगवान गणेश की कृपा प्राप्त करते हैं। श्री महागणपति वज्र पंजर स्तवचम विनियोगः। ओमस्य श्री महागणपति वज्र पंजर कवचस्य श्री भैरव ऋषि गायत्रं छन्दः। श्री महागणपति देवता गं बीजं ह्रीं शक्तिः कुरु कुरु कीलकं वज्र विद्यादि सिद्ध्यर्थे महागणपति वज्र पंजर कवच पाठे विनियोगः। श्री भैरव ऋषये नमः शिरसि गायत्रं छन्दसे नमः मुखे श्री महागणपतिः देवतायै नमः हृदि गं बीजाय नमः गुह्ये ह्रीं शक्तये नमः नाभौ कुरु कुरु कीलकाय नमः पादयोः वज्र विद्यादि सिद्ध्यर्थे महागणपति वज्र पंजर कवच पाठे विनियोगाय नमः शरवाङ्गे। ॐ विघ्नेशं विश्ववन्द्यं सुविपुल यशसं लोकरक्षा प्रदक्षं साक्षात् सर्वापदाशु प्रशमन सुमतिं पार्वती प्राणशूनुं प्रायः सर्वासुरेन्द्रैः ससुरमुनिगणैः साधकैः पूज्यमानं कारुण्येनान्तरायामितभयशमनं विघ्नराजं नमामि। कवचम् ॐ श्रीं ह्रीं गं शिरः पातु महागणपतिः प्रभु विनायको ललाटं मे विघ्नराजो भ्रुवौ मम पातु नेत्रे गणाध्यक्षो नासिकां मे गजाननः श्रुति मे बतु हेरम्बो गण्डौ मे मोदकासनः द्वैमातुरो मुखं पातु चाधरौ पात्वरिन्दमः दन्तान् ममैकदन्तोऽव्यात् वक्रतुण्डो वताद्रशां गाङ्गेयो मे गलं पातु स्कन्धौ सिंहासनो बतु विघ्नान्तको भुजौ पातु हस्तौ मूषकवाहनः ऊरू ममावतान्नित्यं देवस्त्रीपुरघातनः हृदयं मे कुमारोऽव्याञ्जयन्तः पार्श्वे युग्मकं प्रद्युम्नो मे वतात्पृष्ठं नाभिं शङ्करनन्दनः कटिं नन्दिगणः पातु शिष्णं वीरेश्वरो बतु मेढ्रे मे बतु सौभाग्यो भृङ्गिरीटी च गुह्यकं विराटको वतादूरु जानु मे पुष्पदन्तकः जङ्घे मम विकर्तव्यात् गुल्फावन्तगणो बतु पादौ चित्तगणः पातु पादाधो लोहितो बतु पादपृष्ठं सुन्दरोऽव्यात् नूपुराढ्यो वपुर्मम विचारो जठरं पातु भूतानि चोग्ररूपकः शिरसः पादपर्यन्तं वपुः सुप्तगणो बतु पादादिमूर्धपर्यन्तं वपुः पातु विनर्तकः विस्मारितं तु यत् स्थानं गणेशस्तत् सदा वतु पूर्वे मां ह्रीं करालोऽव्यादाग्नेये विकरालकः दक्षिणे पातु संहारो नैऋत्येरुरु भैरवः पश्चिमे मां महाकालो वायौ कालाग्निभैरवः उत्तरे मां सितास्योऽव्यादैशान्यामसितात्मकः प्रभाते शतपत्रोऽव्यात् सहस्रारस्तु मध्यमे दन्तमालादिनान्ते व्यान्निशि पात्रं सदावतु कलशो मां निशीथे व्यान्निशान्ते परशुस्तथा सर्वत्र सर्वदा पातु शङ्खयुग्मं च मद्वपुः ॐ ॐ राजकुले हौं हौं रणभये ह्रीं ह्रीं कुद्दूतेवता श्रीं श्रीं शत्रुग्रहे ससौ जलभये क्लीं क्लीं वनान्ते बतु ग्लौं ग्लूं ग्लैं ग्लं सत्त्वभीतिषु महाव्याध्यार्तिषु ग्लौं गं गौं नित्यं यक्षपिशाच भूत
भूतफणिषु ग्लौं गं गणेशोऽवतु फलश्रुति इतीदं कवचं गुह्यं सर्वतन्त्रेषु गोपितं वज्रपञ्जरनामानं गणेशस्य महात्मनः अङ्गभूतं मनुमयं सर्वाचारैकसाधनं विनानेन न सिद्धिः स्यात् पूजनस्य जपस्य च तस्मात्तु कवचं पुण्यं पठेद्वा धारयेत् सदा तस्य सिद्धिर्महादेवी करस्था पारलौकिकी यं यं कामयते कामं तं तं प्राप्नोति पाठतः अर्धरात्रे पठेन्नित्यं सर्वाभीष्टफलं लभेत् इति गुह्यं सुकवचं महागणपतेः प्रियं सर्वसिद्धिमयं दिव्यं गोपयेत परमेश्वरी श्रीरुद्रयामले तन्त्रे महागणपतिकवचं सम्पूर्णम् ॐ गङ्गणपतये नमः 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 श्रीमहागणपति वज्रपञ्जरस्तवचं विनियोगः ओमस्य श्रीमहागणपति वज्रपञ्जरकवचस्य श्रीभैरवऋषिः गायत्रं छन्दः श्रीमहागणपतिदेवता गम्बीजं ह्रीं शक्तिः कुरु कुरु कीलकं वज्रविद्यादिसिद्ध्यर्थे महागणपति वज्रपञ्जरकवचपाठे विनियोगः श्रीभैरवऋषये नमः शिरसि गायत्रं छन्दसै नमः मुखे श्रीमहागणपतिः देवतायै नमः हृदि गम्बीजाय नमः गुह्ये ह्रीं शक्तये नमः नाभौ कुरु कुरु कीलकाय नमः पादयोः वज्रविद्यादिसिद्ध्यर्थे महागणपति वज्रपञ्जरकवचपाठे विनियोगाय नमः शरवाङ्गे ॐ विघ्नेशं विश्ववन्द्यं सुविपुलयशसं लोकरक्षाप्रदक्षं साक्षात् सर्वापदाशु प्रशमनसुमतिं पार्वती प्राणशूनुं प्रायः सर्वासुरेन्द्रैः ससुरमुनिगणैः साधकैः पूज्यमानं कारुण्येनान्तरायामितभयशमनं विघ्नराजं नमामि कवचम् ॐ श्रीं ह्रीं गं शिरः पातु महागणपतिः प्रभु विनायको ललाटं मे विघ्नराजो भ्रुवौ मम पातु नेत्रे गणाध्यक्षो नासिकां मे गजाननः श्रुति मे बतु हेरम्बो गण्डौ मे मोदकासनः द्वैमातुरो मुखं पातु चाधरौ पात्वरिन्दमः दन्तान्ममैकदन्तोऽव्याद् वक्रतुण्डो वताद्रशां गाङ्गेयो मे गलं पातु स्कन्धौ सिंहासनो बतु विघ्नान्तको भुजौ पातु हस्तौ मूषकवाहनः ऊरू ममावतान्नित्यं देवस्त्रीपुरघातनः हृदयं मे कुमारोऽव्याञ्जयन्तः पार्श्वे युग्मकं प्रद्युम्नो मे वतात्पृष्ठं नाभिं शङ्करनन्दनः कटिं नन्दिगणः पातु शिष्णं वीरेश्वरो बतु मेढ्रे मे बतु सौभाग्यो भृङ्गिरीटी च गुह्यकं विराटको वतादूरु जानु मे पुष्पदन्तकः जङ्घे मम विकर्तव्यात् गुल्फावन्तगणो बतु पादौ चित्तगणः पातु पादाधो लोहितो बतु पादपृष्ठं सुन्दरोऽव्यात् नूपुराढ्यो वपुर्मम विचारो जठरं पातु भूतानि चोग्ररूपकः शिरसः पादपर्यन्तं वपुः सुप्तगणो बतु पादादिमूर्धपर्यन्तं वपुः पातु विनर्तकः विस्मारितं तु यत् स्थानं गणेशस्तत् सदावतु पूर्वे मां ह्रीं करालोऽव्यादाग्नेये विकरालकः दक्षिणे पातु संहारो नैऋत्ये रुरुभैरवः पश्चिमे मां महाकालो वायौ कालाग्निभैरवः उत्तरे मां सितास्योऽव्यादैशान्यामसितात्मकः प्रभाते शतपत्रोऽव्यात् सहस्रारस्तु मध्यमे दन्तमालादिनान्ते व्यान्निशि पात्रं सदावतु कलशो मां निशीथे व्यान्निशान्ते परशुस्तथा शरवत्र
सर्वदा पातु संख्ययुग्मं च मद्वपुः। ॐ ॐ राजकुले हौं हौं रणभये ह्रीं ह्रीं कुद्दूतेवता श्रीं श्रीं शत्रुग्रहे ससौं जलभये क्लीं क्लीं वनान्ते वतु ग्लौं ग्लूं ग्लैं ग्लं सत्त्वभीतिषु महाव्याध्यार्तिषु ग्लौं गं गौं नित्यं यक्षपिशाचभूतफणिषु ग्लौं गं गणेशोऽवतु। फलश्रुति इतीदं कवचं गुह्यं सर्वतन्त्रेषु गोपितं वज्रपञ्जरनामानं गणेशस्य महात्मनः अङ्गभूतं मनुमयं सर्वाचारैकसाधनं विनानेन न सिद्धिः स्यात् पूजनस्य जपस्य च तस्मात्तु कवचं पुण्यं पठेद्वा धारयेत् सदा तस्य सिद्धिर्महादेवी करस्था पारलौकिकी यं यं कामयते कामं तं तं प्राप्नोति पाठतः अर्धरात्रे पठेन्नित्यं सर्वाभीष्टफलं लभेत् इति गुह्यं सुकवचं महागणपतेः प्रियं सर्वसिद्धिमयं दिव्यं गोपयेत परमेश्वरी श्रीरुद्रयामले तन्त्रे महागणपतिकवचं सम्पूर्णम्। ॐ गङ्गणपतये नमः। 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 श्रीमहागणपति वज्रपञ्जरस्तवचं विनियोगः। ओमस्य श्रीमहागणपति वज्रपञ्जरकवचस्य श्रीभैरवऋषिः गायत्रं छन्दः श्रीमहागणपतिदेवता गम्बीजं ह्रीं शक्तिः कुरु कुरु कीलकं वज्रविद्यादिसिद्ध्यर्थे महागणपति वज्रपञ्जरकवचपाठे विनियोगः। श्रीभैरवऋषये नमः शिरसि गायत्रं छन्दसै नमः मुखे श्रीमहागणपतिः देवतायै नमः हृदि गम्बीजाय नमः गुह्ये ह्रीं शक्तये नमः नाभौ कुरु कुरु कीलकाय नमः पादयोः वज्रविद्यादिसिद्ध्यर्थे महागणपति वज्रपञ्जरकवचपाठे विनियोगाय नमः शरवाङ्गे। ॐ विघ्नेशं विश्ववन्द्यं सुविपुलयशसं लोकरक्षाप्रदक्षं साक्षात् सर्वापदाशु प्रशमनसुमतिं पार्वती प्राणसूनुं प्रायः सर्वासुरेन्द्रैः ससुरमुनिगणैः साधकैः पूज्यमानं कारुण्येनान्तरायामितभयशमनं विघ्नराजं नमामि। कवचम् ॐ श्रीं ह्रीं गं शिरः पातु महागणपतिः प्रभु विनायको ललाटं मे विघ्नराजो भ्रुवौ मम पातु नेत्रे गणाध्यक्षो नासिकां मे गजाननः श्रुति मे बतु हेरम्बो गण्डौ मे मोदकासनः द्वैमातुरो मुखं पातु चाधरौ पात्वरिन्दमः दन्तान्ममैकदन्तोऽद्यात् वक्रतुण्डो वताद्रशां गाङ्गेयो मे गलं पातु स्कन्धौ सिंहासनो वतु विघ्नान्तको भुजौ पातु हस्तौ मूषकवाहनः ऊरू ममावतान्नित्यं देवस्त्रीपुरघातनः हृदयं मे कुमारोऽव्याञ्जयन्तः पार्श्वे युग्मकं प्रद्युम्नो मे वतात्पृष्ठं नाभिं शङ्करनन्दनः कटिं नन्दिगणः पातु शिष्णं वीरेश्वरो वतु मेढ्रे मे वतु सौभाग्यो भृङ्गिरीटी च गुह्यकं विराटको वतादूरु जानु मे पुष्पदन्तकः जङ्घे मम विकर्तव्यात् गुल्फावन्तगणो वतु पादौ चित्तगणः पातु पादाधो लोहितो वतु पादपृष्ठं सुन्दरोऽव्यात् नूपुराढ्यो वपुर्मम विचारो जठरं पातु भूतानि चोग्ररूपकः शिरसः पादपर्यन्तं वपुः सुप्तगणो वतु पादादिमूर्धपर्यन्तं वपुः पातु विनर्तकः विस्मारितं तु यत् स्थानं गणेशस्तत् सदावतु पूर्वे मां ह्रीं करालोऽव्यादाग्नेय
ये विकरालकः दक्षिणे पातु संहारो नैऋत्येरूरु भैरवः पश्चिमे मां महाकालो वायौ कालाग्निभैरवः उत्तरे मां सितास्योऽव्या दैशान्यामसितात्मकः प्रभाते शतपत्रोऽव्यात् सहस्रारस्तु मध्यमे दन्तमालादिनान्ते व्यान्निशि पात्रं सदावतु कलशो मां निशीथे व्यान्निशान्ते परशुस्तथा शर्वत्र सर्वदा पातु संख्ययुगमं च मद्वपुः ॐ ॐ राजकुले हौं हौं रणभये ह्रीं ह्रीं कुद्दूतेवता श्रीं श्रीं शत्रुग्रहे ससौं जलभये क्लीं क्लीं वनान्ते वतु ग्लौं ग्लूं ग्लैं ग्लं सत्त्वभीतिषु महाव्याध्यार्तिषु ग्लौं गं गौं नित्यं यक्षपिशाचभूतफणिषु ग्लौं गं गणेशोऽवतु फलश्रुति इतीदं कवचं गुह्यं सर्वतन्त्रेषु गोपितं वज्रपञ्जरनामानं गणेशस्य महात्मनः अङ्गभूतं मनुमयं सर्वाचारैकसाधनं विनानेन न सिद्धिः स्यात् पूजनस्य जपस्य च तस्मात्तु कवचं पुण्यं पठेद्वा धारयेत् सदा तस्य सिद्धिर्महादेवी करस्था पारलौकिकी यं यं कामयते कामं तं तं प्राप्नोति पाठतः अर्धरात्रे पठेन्नित्यं सर्वाभीष्टफलं लभेत् इति गुह्यं सुकवचं महागणपतेः प्रियं सर्वसिद्धिमयं दिव्यं गोपयेत परमेश्वरी श्रीरुद्रयामले तन्त्रे महागणपतिकवचं सम्पूर्णम् ॐ गङ्गणपतये नमः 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 श्रीमहागणपति वज्रपञ्जरस्तवचं विनियोगः ओमस्य श्रीमहागणपति वज्रपञ्जरकवचस्य श्रीभैरवऋषिः गायत्रं छन्दः श्रीमहागणपतिदेवता गम्बीजं ह्रीं शक्तिः कुरु कुरु कीलकं वज्रविद्यादिसिद्ध्यर्थे महागणपति वज्रपञ्जरकवचपाठे विनियोगः श्रीभैरवऋषये नमः शिरसि गायत्रं छन्दसै नमः मुखे श्रीमहागणपतिः देवतायै नमः हृदि गम्बीजाय नमः गुह्ये ह्रीं शक्तये नमः नाभौ कुरु कुरु कीलकाय नमः पादयोः वज्रविद्यादिसिद्ध्यर्थे महागणपति वज्रपञ्जरकवचपाठे विनियोगाय नमः शरवाङ्गे ॐ विघ्नेशं विश्ववन्द्यं सुविपुलयशसं लोकरक्षाप्रदक्षं साक्षात् सर्वापदाशु प्रशमनसुमतिं पार्वती प्राणसूनुं प्रायः सर्वासुरेन्द्रैः ससुरमुनिगणैः साधकैः पूज्यमानं कारुण्येनान्तरायामितभयशमनं विघ्नराजं नमामि कवचम् ॐ श्रीं ह्रीं गं शिरः पातु महागणपतिः प्रभु विनायको ललाटं मे विघ्नराजो भ्रुवौ मम पातु नेत्रे गणाध्यक्षो नासिकां मे गजाननः श्रुति मे बतु हेरम्बो गण्डौ मे मोदकासनः द्वैमातुरो मुखं पातु चाधरौ पात्वरिन्दमः दन्तान्ममैकदन्तोऽव्याद् वक्रतुण्डो वताद्रशां गाङ्गेयो मे गलं पातु स्कन्धौ सिंहासनो बतु विघ्नान्तको भुजौ पातु हस्तौ मूषकवाहनः ऊरू ममावतान्नित्यं देवस्त्रीपुरघातनः हृदयं मे कुमारोऽव्याञ्जयन्तः पार्श्वे युग्मकं प्रद्युम्नो मे वतात्पृष्ठं नाभिं शङ्करनन्दनः कटिं नन्दिगणः पातु शिष्णं वीरेश्वरो वतु मेढ्रे मे वतु सौभाग्यो भृङ्गिरीटी च गुह्यकं विराटको वतादूरु जानू मे पुष्पदन्तकः जङ्घे मम विकर्तव्यात् गुल्फावन्तगणो वतु पादौ चित्तगणः पातु
पादाधो लोहितोऽवतु पादपृष्ठं सुन्दरोऽव्यात् नूपुराढ्यो वपुर्मम विचारो जठरं पातु भूतानि चोग्ररूपकः शिरसः पादपर्यन्तं वपुः सुप्तगणोऽवतु पादादिमूर्धपर्यन्तं वपुः पातु विनर्तकः विस्मारितं तु यत् स्थानं गणेशस्तत् सदावतु पूर्वे मां ह्रीं करालोऽव्यादाग्नेये विकरालकः दक्षिणे पातु संहारो नैऋत्येरुभैरवः पश्चिमे मां महाकालो वायौ कालाग्निभैरवः उत्तरे मां सितास्योऽव्यादैशान्यामसितात्मकः प्रभाते शतपत्रोऽव्यात् सहस्रारस्तु मध्यमे दन्तमालादिनान्ते व्यान्निशि पात्रं सदावतु कलशो मां निशीथे व्यान्निशान्ते परशुस्तथा सर्वत्र सर्वदा पातु संख्ययुगमं च मद्वपुः ॐ ॐ राजकुले हौं हौं रणभये ह्रीं ह्रीं कुद्दूतेवता श्रीं श्रीं शत्रुग्रहे ससौं जलभये क्लीं क्लीं वनान्ते वतु ग्लौं ग्लूं ग्लैं ग्लं सत्त्वभीतिषु महाभ्याध्यार्तिषु ग्लौं गं गौं नित्यं यक्षपिशाचभूतफणिषु ग्लौं गं गणेशोऽवतु फलश्रुति इतीदं कवचं गुह्यं सर्वतन्त्रेषु गोपितं वज्रपञ्जरनामानं गणेशस्य महात्मनः अङ्गभूतं मनुमयं सर्वाचारैकसाधनं विनानेन न सिद्धिः स्यात् पूजनस्य जपस्य च तस्मात्तु कवचं पुण्यं पठेद्वा धारयेत् सदा तस्य सिद्धिर्महादेवी करस्था पारलौकिकी यं यं कामयते कामं तं तं प्राप्नोति पाठतः अर्धरात्रे पठेन्नित्यं सर्वाभीष्टफलं लभेत् इति गुह्यं सुकवचं महागणपतेः प्रियं सर्वसिद्धिमयं दिव्यं गोप एत परमेश्वरी श्रीरुद्रयामले तन्त्रे महागणपतिकवचं सम्पूर्णम् ॐ गङ्गणपतये नमः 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 महागणपति वज्रपञ्जरस्तवचं विनियोगः ओमस्य श्रीमहागणपति वज्रपञ्जरकवचस्य श्रीभैरवऋषिः गायत्रं छन्दः श्रीमहागणपतिदेवता गम्बीजं ह्रीं शक्तिः कुरु कुरु कीलकं वज्रविद्यादिसिद्ध्यर्थे महागणपति वज्रपञ्जरकवचपाठे विनियोगः श्रीभैरवऋषये नमः शिरसि गायत्रं छन्दसै नमः मुखे श्रीमहागणपतिः देवतायै नमः हृदि गम्बीजाय नमः गुह्ये ह्रीं शक्तये नमः नाभौ कुरु कुरु कीलकाय नमः पादयोः वज्रविद्यादिसिद्ध्यर्थे महागणपति वज्रपञ्जरकवचपाठे विनियोगाय नमः शरवाङ्गे ॐ विघ्नेशं विश्ववन्द्यं सुविपुलयशसं लोकरक्षाप्रदक्षं साक्षात् सर्वापदाशु प्रशमनसुमतिं पार्वती प्राणसूनुं प्रायः सर्वासुरेन्द्रैः ससुरमुनिगणैः साधकैः पूज्यमानं कारुण्येनान्तरायामितभयशमनं विघ्नराजं नमामि कवचम् ॐ श्रीं ह्रीं गं शिरः पातु महागणपतिः प्रभु विनायको ललाटं मे विघ्नराजो भ्रुवौ मम पातु नेत्रे गणाध्यक्षो नासिकां मे गजाननः श्रुति मे बतु हेरम्बो गण्डौ मे मोदकासनः द्वैमातुरो मुखं पातु चाधरौ पात्वरिन्दमः दन्तान्ममैकदन्तोऽव्यात् वक्रतुण्डो वताद्रशां गाङ्गेयो मे
गलं पातु स्कन्धौ सिंहासनोऽवतु विघ्नान्तको भुजौ पातु हस्तौ मूषकवाहनः ऊरू ममावतान्नित्यं देवस्त्रीपुरघातनः हृदयं मे कुमारो व्याञ्जयन्तः पार्श्वे युग्मकं प्रद्युम्नो मेऽवतात् पृष्ठं नाभिं शङ्करनन्दनः कटिं नन्दिगणः पातु शिष्णं वीरेश्वरोऽवतु मेढ्रे मेऽवतु सौभाग्यो भृङ्गिरीटी च गुह्यकं विराटकोऽवतादूरु जानु मे पुष्पदन्तकः जङ्घे मम विकर्तव्यात् गुल्फावन्तगणोऽवतु पादौ चित्तगणः पातु पादाधो लोहितोऽवतु पादपृष्ठं सुन्दरोऽव्यात् नूपुराढ्यो वपुर्मम विचारो जठरं पातु भूतानि चोग्ररूपकः शिरसः पादपर्यन्तं वपुः सुप्तगणोऽवतु पादादिमूर्धपर्यन्तं वपुः पातु विनर्तकः विस्मारितं तु यत्स्थानं गणेशस्तत् सदावतु पूर्वे मां ह्रीं करालोऽव्यादाग्नेये विकरालकः दक्षिणे पातु संहारो नैऋत्येरुभैरवः पश्चिमे मां महाकालो वायौ कालाग्निभैरवः उत्तरे मां सितास्योऽव्यादैशान्यामसितात्मकः प्रभाते शतपत्रोऽव्यात् सहस्रारस्तु मध्यमे दन्तमालादिनान्ते व्यान्निशि पात्रं सदावतु कलशो मां निशीथे व्यान्निशान्ते परशुस्तथा सर्वत्र सर्वदा पातु संख्ययुगमं च मद्वपुः ॐ ॐ राजकुले हौं हौं रणभये ह्रीं ह्रीं कुद्दूतेवता श्रीं श्रीं शत्रुग्रहे ससौं जलभये क्लीं क्लीं वनान्तेवतु ग्लौं ग्लूं ग्लैं ग्लं सत्त्वभीतिषु महाभ्याध्यार्तिषु ग्लौं गं गौं नित्यं यक्षपिशाचभूतफणिषु ग्लौं गं गणेशोऽवतु फलश्रुति इतीदं कवचं गुह्यं सर्वतन्त्रेषु गोपितं वज्रपञ्जरनामानं गणेशस्य महात्मनः अङ्गभूतं मनुमयं सर्वाचारैकसाधनं विनानेन न सिद्धिः स्यात् पूजनस्य जपस्य च तस्मात्तु कवचं पुण्यं पठेद्वा धारयेत् सदा तस्य सिद्धिर्महादेवी करस्था पारलौकिकी यं यं कामयते कामं तं तं प्राप्नोति पाठतः अर्धरात्रे पठेन्नित्यं सर्वाभीष्टफलं लभेत् इति गुह्यं सुकवचं महागणपतेः प्रियं सर्वसिद्धिमयं दिव्यं गोप एत परमेश्वरी श्रीरुद्रयामले तन्त्रे महागणपतिकवचं सम्पूर्णम् ॐ गङ्गणपतये नमः ॐ गङ्गणपतये नमः ॐ गङ्गणपतये नमः ॐ गङ्गणपतये नमः ॐ गङ्गणपतये नमः।